श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्तेषु अदादिप्रकरणं पठन्तः स्मः। अदादिप्रकरणस्यास्य अस्माकं क्रमे नवमः पाठः गतपाठः प्रवृत्तः। पाठस्यास्य आरम्भे तावत् अस्माभिः तत्र इक्स्मरणे इति धातोः रूपाणि पठितानि। तत्रापि विशेषेण वार्तिकम् एकं पठितम्। इण्वदिक् इति वक्तव्यम्, इण्वत् इकः इति वक्तव्यम्, नाम इकः इण्वत् कार्यं वक्तव्यम् इति। अतः तस्य अधियन्ति अध्यगात् इति विशिष्टानि रूपाणि, किञ्च तत्तल्लकारे पठितानि रूपाणि दृष्टानि। तदनन्तरं तत्र कश्चन विशेषः अपि लक्षितः, यत् अयमपि अधिपूर्वः एव भवति धातुः इक् इति। तत्र मूले उक्तं केचित्तु आर्धधातुक अधिकारोक्तस्य एव अतिदेशमाहुः तन्मते यणन तथा च भट्टिः ससीतयो राघवयोः अधीयन् इति कश्चन ग्रन्थस्थः सिद्धान्तः पठितः, काव्यप्रमाणपूर्वकं भट्टिकाव्यम् आदाय विचारितं। ततः गतिव्याप्तिप्रजनकान्त्यसनखादनेषु इति धातुः पठितः। अस्य अर्थः अपि सरलतया यः ग्रन्थे उक्तः, यथा प्रजनं, गर्भग्रहणम्, असनं, क्षेपणम् इति। तदनन्तरं वेतिवीतः, वियन्ति इत्यादीनि रूपाणि अस्य धातोः अपि दृष्टानि। ततः तत्र उक्तं यत् अडागमे सति अनेकात्वात् यणिति केचित् इति, अव्यन् इति। तदनन्तरम् उक्तम् अत्र ईकारोऽपि धात्वन्तरं प्रश्लिष्यते, अतः एति, ईतः, इयन्ति इत्यादीनि रूपाणि अपि भवन्ति। ततः या प्रापणे इति अग्रिमः धातुः अस्माभिः पठितः। तत्रोक्तं प्रापणम् इह गतिः, प्रणियाति, यातः, यान्ति, अर्थात् याति, यातः, यान्ति इत्यादीनि रूपाणि तत्र दृष्टानि। अत्र लङि कश्चन विशेषः अस्माभिः दृष्टः। तदर्थं सूत्रम् अस्माभिः पठितं, लङश्शाकटायनस्यैव इति। आदन्तात् परस्य लङोझेर्जुस्वा स्यात् इति अर्थः दृष्टः। अयुः, अयान्, ततः यायात्, यायाताम्, यायास्ताम्, अयासीत् इत्यादीनि अन्यानि अपि रूपाणि अस्माभिः उक्तानि। तदनन्तरं वागतिगन्धनयोः इति अग्रिमः धातुः पठितः। तत्र गन्धनम् अर्थात् सूचनम् इति अर्थः दृष्टः। अतः वाति, वातः, वान्ति इत्यादीनि रूपाणि अस्य धातोः अपि अस्माभिः दृष्टानि। ततः भादीप्तौ, ष्णा शौचे, श्रा पाके, द्रा कुत्सायां गतौ, प्सा भक्षणे, पा रक्षणे, रा दाने, ला आदाने, दाप् लवने इति एते धातवः पठिताः। तत्र प्रणिदाति
प्रणिदाति, दायास्ताम्, अदासीत् इत्यादीनि सर्वाणि अपि रूपाणि अत्र दृष्टानि। ततः अग्रिमः धातुः अस्माभिः पठितुमारब्धः ख्याप्रकथने इति। एतद्धातुसम्बद्धः विशेषः अस्माभिः इतोपि अग्रे पठनीयः वर्तते, परन्तु गतपाठे अस्य आरम्भः तु अस्माभिः कृतः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। प्रणिदाति, प्रणिदातीति, घुत्वाभावात् आशिर्लिङि एत्वं, लुङि लुक् च न इति मत्वा आह, दायास्तामिति अदासीदिति च। ख्याप्रकथने अयं सार्वधातुकमात्रविषय इति मात्रशब्दोपधारणे सार्वधातुके एव अस्य, अत्र मम पुस्तके किञ्चित् लुप्तः वर्तते वर्णः, अतः तद् योजनीयं। सार्वधातुके एव अस्य ख्याधातोः प्रयोगः, न तु आर्धधातुके इत्यर्थः इति व्याख्यागतः अपि एतावान् भागः अस्माभिः गते पाठे पठितः। तत्र अयं पाठः नवमः पाठः अदादिगणस्य सम्पन्नः इत्युक्तमेव। अधुना तावत् अस्माकं क्रमे अस्य अदादिप्रकरणस्य तत्र दशमः पाठः आरब्धो भवति। तदस्मिन् दशमे पाठे अस्माभिः अग्रिमः विचारः, ख्याधातुस्थः यः विचारः कृतः दृश्यते, सः विचारः कर्तव्यः वर्तते, विचारणीयः वर्तते। अस्तु, तर्हि किमुक्तम्? अयं सार्वधातुकमात्रविषयः, नाम सार्वधातुके परत एव अत्र रूपाणि भवन्ति। आर्धधातुकलकारे तु अत्र रूपाणि नैव भवन्ति इति कश्चन सिद्धान्तः। परन्तु कथमिदमुच्यते इति जिज्ञासा भवति खलु। नाम किं सूत्रकारेण स्वयं तथा निर्देशः प्रदत्तः वा, अथवा कोऽपि सिद्धान्तः अत्र विशेषेण अस्ति वा, किमपि वार्तिकम् अथवा क्वचित् काचित् युक्तिः वा इति चेत् तद् अग्रे इदानीं विचारणीयं वर्तते। सार्वधातुकलकाराश्च के, आर्धधातुकलकाराश्च के, तद्वयं जानीमः। लट्, लोट्, लङ्, विधिलिङ् एते सार्वधातुकलकाराः वर्तन्ते। अन्ये तु आर्धधातुकलकाराः भवन्ति इति अस्माकं तत्र परिचयः अस्त्येव। भवतु, तर्हि कथयति। कुत इत्यत आह, व्याख्याता कथयति। कुत इत्यतः नाम अस्य आर्धधातुके परतः प्रयोगः न भवति, सार्वधातुके परत एव प्रयोगः भवति इति कथमुच्यते, कुतः उच्यते, किञ्च तत्र प्रामाण्यम् इत्यतः आह। सस्थानत्वमिति मूले अवलोक्यताम्। सस्थानत्वं नमः ख्यात्रे इति किञ्चन वार्तिकं वर्तते। तत्र कथयति, चक्षिणः ख्याञ् इति सूत्रे ख्यास्थाने क्षाञ् इति वक्तव्यं। यद्यपि मूले अपि अर्थः वक्ष्यते अस्य वार्तिकस्य, परन्तु तत्र भाष्यप्रामाण्यपूर्वकम् अथवा तस्य आरम्भात् अवतरणिकां निबध्नन्
व्याख्याता अस्माकं कृते बोधयन् अस्ति। किमुच्यते? चक्षिणः ख्या इति सूत्रे ख्यास्थाने क्षाय इति वक्तव्यम्। अस्य शकारस्य पूर्वत्रासिद्धम् इत्यधिकारे यकारः वक्तव्यः इत्युक्त्वा प्रयोजनं सौप्रख्ये वुञ् विधिः इति उपक्रम्य, अर्थात् इति आरभ्य सस्थानत्वं नमः ख्यात्रे इत्युक्तं वार्तिके। वार्तिके इत्थम् उक्तम्। तत्र नयम् अध्याहृत्य नमः ख्यात्रे इति सस्थानत्वं न भवति इति व्याख्यातं भाष्ये। वार्तिके यदुक्तं तस्य व्याख्या इत्थं कृता। कथं कृता? नयम् अध्याहृत्य नमः ख्यात्रे इति सस्थानत्वं न भवति। इदं सस्थानत्वं किम् अस्मिन् विषयेपि अग्रे वक्ष्यते इति भाष्ये व्याख्यातं। तदिदं वार्तिकं भाष्यं च ख्याधातोः अस्य सार्वधातुके एव प्रयोगः इत्यत्र ज्ञापकम् इत्यर्थः। कुतः कथयति? तत्र सस्थानपदं व्याचष्टे इति। सस्थानपदम् इत्यस्य अर्थः कः? तद् मूले उक्तं खलु आदौ किम् इति वार्तिकं तद्भाष्यं चेहलिङ्गं। नाम सस्थानत्वं नमः ख्यात्रे इति वार्तिकं यद्भाष्ये उक्तम् इति वार्तिकं यत् पठितं तद्वार्तिकस्थं च यद्भाष्यं, नाम तस्य वार्तिकस्य वार्तिकमादाय तद्वार्तिकमादाय यद्व्याख्यानं कृतं वर्तते तच्च इह लिङ्गम्। इह नाम क्व लिङ्गं? नाम सार्वधातुकमात्रविषयः अयं धातुः। नाम सार्वधातुके परत एव रूपाणि भवन्ति, नान्यथा आर्धधातुके परतः तु रूपाणि न भवन्ति इत्यत्र लिङ्गं भवति। अस्तु, व्याख्याता कथयति सस्थानशब्दं व्याचष्टे, नाम तस्य व्याख्यानं करोति। किम्? सस्थानो जिह्वामूलीयः इति। मूले उक्तं खलु सस्थानो जिह्वामूलीयः सः न इति। व्याख्याता कथयति प्राचीनाचार्यसमयादिति भावः। नाम प्राचीनानाम् आचार्याणां मते इत्थम् उच्यते। नाम तत्र जिह्वामूलीयस्य संज्ञाविशेषः सस्थानम् इति कथयति। सनेति मूले उक्तं किं? सः न इति ख्यायादेशस्य क्षादित्वे प्रयोजनमित्यर्थः इति। सः जिह्वामूलीयः नमः ख्यात्रे इत्यत्र न भवति इति एतत्। नमः ख्यात्रे इति प्रयोगे जिह्वामूलीयः न भवति, नमः इत्यत्र विसर्गः जिह्वामूलीयं न प्राप्नोति इत्यत्र नमः ख्यात्रे इत्यत्र न भवति इति एतत् ख्यायादेशस्य क्षादित्वविधौ शस्य यत्त्वविधौ च प्रयोजनमित्यर्थः। अग्रे कथयति क्षादित्व इति। एवं खलु क्षादित्वकोक्तं मूले अस्ति खलु सः न इति ख्यायादेशस्य क्षादित्वे प्रयोजनमित्यर्थः। कथयति यत्त्वविधौ इति अपि अस्य उपलक्षणं शकारस्थानिकयत्वस्य असिद्धत्वात्। कथयति शर्परे विसर्जनीयः इति विसर्जनीयः इष्टः सिद्ध्यति, जिह्वामूलीयस्तु अनिष्टो न भवति इति भाष्यवार्तिकहृदयम्। अग्रे कथयति ख्याधातोः अस्य आर्धधातुकेपि, इदानीं मुख्यं विषयम् अधुना वदन्नस्ति, एतावता सर्वं वार्तिकं बोधितं।
नाम इदानीं यः विषयः अस्माभिः आरब्धः कः नाम अयं सार्वधातुकमात्रविषय एव इति कथयति। ख्याधातोः अस्य आर्धधातुके अपि प्रयोगसत्त्वे तु यदि आर्धधातुके सत्ये अपि प्रयोगः अस्य स्यात् तर्हि तु तृजन्ते ख्यातृशब्दे यकारस्य शकारस्थानिकत्वाभावात् असिद्धत्वाभावात् शर्परे विसर्जनीयः इत्यस्य अप्रवृत्तौ कुप्वोः कफ्पौ च इति जिह्वामूल्यो दुर्वारः स्यात् वा न वा। ततश्च दुर्वारः स्यात्, अपि च इदं वार्तिकम् अपि न सङ्गच्छेत। कथयति ततश्च आर्थधातुके सर्वत्र न ख्याधातोः प्रयोगः इति विज्ञायते ज्ञापकस्य सामान्यापेक्षत्वादिति भावः इति काचित् युक्तिः अत्र उक्ता वर्तते। इदानीं नाम चक्षिङ् धातोः अपि च ख्यायादेशः यः वर्तते सः क्षायादेशः वर्तते। तत्र त्रिपाद्याम् इदं विधानं भवति, तर्हि तत्र सिद्धत्वम् असिद्धत्वं च कथं भवति इति सर्वम् अपि वयं पूर्वं पठितवन्तः स्मः। अत्र ईषद् नूतनः विषयः आगतः, परन्तु व्याख्यात्रा अतीव सरलतया अयं विषयः अस्माकं कृते बोधितः। इतोपि तत्र चिन्तनस्य तु अपेक्षा भवत्येव। समीचीनं। ततः कथयति अग्रे सम्पूर्वस्येति उक्तं खलु, सम्पूर्वस्य ख्यातेः प्रयोगो न इति न्यासकारः। तत्र जिनेन्द्रबुद्धिमहोदयः काशिका ग्रन्थस्य व्याख्याता न्यासकारः इत्युच्यते खलु। तर्हि किं कथयति, सार्वधातुके अपि इति भावः सम्पूर्वस्य ख्यातेः प्रयोगः न। सम्पूर्वकः यः ख्याधातुः वर्तते तस्य सार्वधातुके परतः अपि प्रयोगः न भवति। कथयति अत्र व्याख्यानमेव शरणं, व्याख्यानं च प्रयोगानुरोधेन भवति इति अपि वयं जानीमः। सम्यक् कथयति एवञ्च संख्याति इत्यादि नास्ति इति फलितं। नाम संख्याति इति प्रयोगः न भवति इति। संख्यादिशब्दास्तु ख्यायादेशस्येति बोध्यम् इति। संख्या इति कथं सिद्ध्यति, आकारान्तः यः शब्दः तत्र ख्यायादेशस्य देशानन्तरं ख्यायादेशानन्तरं ते शब्दाः सिद्ध्यन्ति इति भावः। संख्या, संख्यानम्, उपसंख्यानम् इत्यादयः प्रयुज्यन्ते खलु अस्माभिः। समीचीनम्। इति कश्चन सैद्धान्तिकः विशेषः एतद्धातुगतः अस्माभिः पठितः। अधुना रूपाणि पश्यामः। तत्र लट् सार्वधातुलकारः इति कृत्वा ख्याति ख्यातः ख्यान्ति, ख्यासि ख्यातः ख्याथ, ख्यामि ख्यावः ख्यामः इति इमानि लटि रूपाणि भवन्ति। ततः लोटि ख्यातु ख्यातात् ख्यातं ख्यातां ख्यान्तु, ख्याहि ख्यातात् ख्यातं ख्यात, ख्यानि ख्याव ख्याम। सम्यक्। तदनन्तरं लङि, लङपि सार्वधातुलकारः वर्तते। अख्यात् अख्याताम्, अख्युः अख्यान्, बहुवचने रूपद्वयं। यतोहि अस्माभिः पठितं खलु लङशाकटायनस्यैव आदन्तात् परस्य लङो झेर्जुस्वा स्यात्। अतः पूर्वं यथा अयुः अयान् इति रूपद्वयं साधितं खलु, तद् प्रकृते अपि अख्युः अख्यान् मध्यमपुरुषे, अख्याः अख्यातम् अख्यात, अख्याम् अख्याव अख्याम। सम्यक्।
तदनन्तरं विधिलिङ्लकारः अपि सार्वधातुकलकारः खलु, अतः ख्यायात्, ख्यायातां, ख्यायुः, ख्यायाः, ख्यायातं, ख्यायात, ख्यायां, ख्यायाव, ख्यायाम इति इमानि रूपाणि च अत्र भवन्ति। समीचीनं। ततः एतद्धातुगतः विशेषः भवति सम्पन्नः। अग्रे अधुना धातुः अस्ति तत्र मा माने इति अस्य धातोः रूपाणि पठनीयानि। कथयति तत्र मानं परिमितिः इति भावः। परिमितिः नाम परिमाणविशेषः। सम्यक्। अतः परिमाणं कर्तुं परिमाणार्थे अयं धातुः प्रयुज्यते। सम्यक्। तदाह अकर्मक इति मूले उच्यते खलु। अकर्मकः माति घृतं पात्रे अस्मिन्निति उदाहरणम् इति। एवं खलु, नाम माति घृतं पात्रे, नाम अस्मिन् पात्रे घृतं माति कथयति परिमितं भवति इत्यर्थः। सङ्गृहीतं भवति इति यावत् न घृतम् अस्मिन् पात्रे माति, अत्र अस्मिन् वाक्ये घृतमेव कर्तृत्वं भजते इति स्मर्तव्यं। न तु अत्र इत्थं वक्तव्यं देवदत्तः घृतं माति पात्रे अस्मिन्, यतोहि धातुः अयम् अकर्मकः इति खलु उच्यमानमस्ति। कथयति परिमितं भवति इत्यर्थः सङ्गृहीतं भवति इति यावत् अग्रे कथयति अत्र अर्थे शिष्टप्रयोगसंवादं दर्शयति इति। कथयति तनौ ममुस्तत्र न कैटभद्विषः इति माघः। तनौ ममुः, ममुः इति लिटः प्रयोगः वर्तते। कथयति तनौ ममुस्तत्र न तपोधनाभ्यागमसम्भवाः मुदः इति माघकाव्ये। अस्य अर्थमपि व्याख्याता कुर्वन्नस्ति, पश्यन्तु। तपोधनस्य, नारदस्य, तपोधनम् इति आगतं खलु, तपोधन अभ्यागमसम्भवः मुदः इति एकमेकं विच्छित्य कथयन् अस्ति व्याख्याता। पठामः। तपोधनस्य अर्थात् नारदस्य, अभ्यागमेन अर्थात् आगमनेन सम्भवाः मुदः, मुदः नाम सन्तोषाः अथवा प्रसन्नताः। कैटभद्विषः नाम कैटभस्य यः शत्रुः वर्तते तस्य, सः कः? श्रीकृष्णः, अर्थात् श्रीकृष्णस्य। तत् कथयति व्याख्याता अग्रे कथयति तनौ अर्थात् शरीरे न ममुः परिमिताः न बभूवुः इति। के? मुदः अर्थात् सन्तोषाः, तं दृष्ट्वा तथा सन्तुष्टः सः। आधिक्यान्न सङ्गृहीताः बभूवुः इति यावत् इति प्रयोगं माधातोः कविना कृतं प्रयोगम् अथवा शिष्टप्रयोगं पुरस्कृत्य अत्र बोधितवान्। समीचीनं। ततः कथयति व्याख्याता इङ्गितं करोति अर्थान्तरे त्विति। कथयति उपसर्गवशेन अर्थान्तरे तु सकर्मकः इति कथयति। एवं खलु।
उपसर्गवशात् धातोः अर्थान्तरं भवति तदा तु सकर्मकत्वं भवति। व्याख्याता कथयति परिच्छेदे इत्यर्थः। अर्थान्तरे परिच्छेदार्थे पूर्वं किमुक्तं मानार्थे नाम तत्र मानम् उक्तं परिमितिः, परिच्छेदार्थे तु तत्र सकर्मकत्वं भवति। उदरमिति मूले पश्यन्तु, उदरं परिमाति मुष्टिना। नैषधकाव्यस्य इदम् उदाहरणमस्ति, तद् व्याख्याता कथयन्नस्ति किम्, उदरं परिमाति मुष्टिना कुतुकी कोऽपि दमस्वसुः किमु इति नैषधकाव्ये। कोऽर्थः कथयति, कोऽपि कुतुकी, कुतुकम् अस्य अस्ति इति कुतुकी इति स्यात् इति चिन्तयामि। कोऽपि कुतुकी दमस्वसुः अर्थात् दमयन्त्याः उदरं मुष्टिना परिमाति किमु परिगृह्णाति इत्यर्थः इति अर्थः वर्तते। नाम तर्हि नाम अत्र प्रसङ्गे पर्युपसर्गपूर्वकात् मा धातोः अर्थान्तरत्वे सति तत्र सकर्मकत्वमपि भवति इति भावः। अग्रे कथयति नेर्गदनदपद सूत्रमस्ति खलु, पूर्वं पठितं खलु अस्माभिः। नेर्गदनदपतपदघुमास्यति हन्ति याति वाति द्राति प्साति वपति शाम्यति चिनोति तेग्धिषु च नेर्गदनदपतघुमा मा मा इति अस्ति खलु तत्र। तर्हि तत्र किम् अस्य ग्रहणं भवेत् वा इति कथयति। नास्य ग्रहणम् इति मूले उक्तं। नेर्गद इत्यत्र नास्य ग्रहणं, तत्र तु अस्य ग्रहणं नास्ति। कुतः कथयति, घुप्रकृतिम् आङ् इति भाष्यादिति भावः। घुप्रकृतिकम् आङ् इति भाष्यादिति भावः। तत्र मा इत्यस्य ग्रहणं न भवति सत्यं, नैव घुप्रकृतिमाङ् इति, प्रकृतिकम् इति नास्ति, घुप्रकृतिमाङ्। कथमस्य विच्छेदः कर्तव्यः, घुप्रकृतिम् आङ् इति तु नास्ति, घुप्रकृतिमाङ्। यतोहि माङ् मा इत्यस्य सम्बन्धः खलु अत्र प्रचरति, अतः तत्र घुप्रकृति नाम दादाघुधाघुसंज्ञकानाम् अपि च माङः तत्र मा इत्यनेन माङ् इति धातुः ग्राह्यः इति भाष्ये उक्तं वर्तते। अतः कृत्वा प्रकृते नेरकद इति सूत्रे भाष्ये कदाचित् स्यात् द्रष्टव्यम्। अतः अन्यः यः मा धातुः सः तु नेरकदनद इति णत्वप्रपञ्चे न पठ्यते इति कथयति। एवञ्च शेषे विभाषाखादावशान्तोपदेशे इति सूत्रं पठितं खलु पूर्वम्। इति णत्वविकल्पः इति मत्वा आह प्रणिमाति प्रनिमाति इति। तर्हि नेरगद इत्यनेन णत्वं नित्यतैव न भवति, परन्तु शेषे विभाषाखादावशान्तोपदेशे इत्यनेन सूत्रेण प्रकृते इमानि रूपाणि भवन्ति इति भावः। नाम विकल्पेन णत्वं भवति यदि तादृशी णत्वस्थितिः वर्तते, सा च अत्र वर्तते। प्र-नि इत्यनयोः द्वयोः समावेशः अत्र अस्ति एवं खलु। ततः सैद्धान्तिकः विषयः ज्ञातः पठितः। अधुना रूपाणि वदामः। लटि तावत् तत्र माति मातः मान्ति एवं खलु। मध्यमपुरुषे मासि माथः माथा मामि मावः मामः। सम्यक्।
लिटि ममौ ममतुः ममुः ममाथ ममिथ ममथुः मम ममौ ममिव ममिम सम्यक् लुटि माता मातारौ मातारः मातासि मातास्थः मातास्थ मातास्मि मातास्वः मातास्मः लृटि मास्यति मास्यतः मास्यन्ति मास्यसि मास्यथः मास्यथः मास्यामि मास्यावः मास्यामः व्याख्याता अपि यत्र यत्र विशेषः अस्ति तत्तत् कथयन् अस्ति यथा ममं ममिथ ममाथ ममिव माता लुटः इति एकं रूपम् उक्तवान् लृटः अपि उक्तवान् मास्यति अग्रे अधुना लोटः कथयन् अस्ति मातु कथं रूपाणि मातु मातात् मातां मान्तु माहि मातात् मातं माता मानिमाव मामा तदनन्तरं लङि लङः एकं रूपं कथयति अमात् व्याख्यातः अन्यानि रूपाणि कथम् अमात् अमाताम् अमुः अमान् शाकटायनस्यैव इत्यपि स्मर्तव्यं बहुवचने अमाह अमातम् अमाता अमाम् अमाव अमाम सम्यक् तदनन्तरं विधिलिङ् लकारः अग्रे भवति अतः तत्र मायात् मायास्तां मायासुः मायाः मायातं नैव मायात् मायातां मायुः मायाः मायातं मायाता मायां मायाव मायाम सम्यक् आशीर्लिङि तदेव एत्वविकल्पः स्मर्तव्यः अतः तत्र मायात् मायास्तां मायासुः मायाः मायास्तं मायास्ता मायासं मायास्व मायास्म इति एकविधानि रूपाणि एत्वपक्षे मेयात् मेयास्तां मेयासुः मेयाः मेयास्तं मेयास्त मेयासं मेयास्व मेयास्म खलु ततः अग्रे तत्र लुङ्लकारः भवति तत्र लुङि तावत् रूपाणि भवन्ति अमासीत् इति एकं रूपं व्याख्यात्र प्रदत्तं वर्तते अमासीत् अमासिष्टाम् अमासिषुः अमासीः अमासिष्टम् अमासिष्टः अमासिषम् अमासिष्व अमासिष्म सम्यक् ततः लृङ्लकारः अमास्यत् अमास्यताम् अमास्यन् अमास्यः अमास्यतम् अमास्यत अमास्यम् अमास्याव अमास्याम इति इमानि रूपाणि अत्र भवन्ति समीचीनं ततः तत्र अग्रिमः धातुः ग्राह्यः वर्तते अग्रे धातुः भवति वचपरिभाषणे इत्यस्ति मूले उक्तं खलु परिभाषणे खलु परिभाषणं नाम कथनं व्याख्याता कथयति अनिट् अयम् अनिड् वर्तते तच्च सा च व्यवस्था अनिट् कारिकाभिः सविस्तरम् अस्माभिः पूर्वं पठितैव सम्यक् ततः मूले किं कथयति वक्तिवक्तः इति वक्तिवक्तः प्रथमपुरुष लटि प्रथमपुरुषस्य एकवचने वक्ति द्विवचने वक्तः सम्यक् अयमन्ति इति मूले पश्यन्तु अयमन्ति परो न प्रयुज्यते बहुवचनपरः इत्यन्ये झिपरः इत्यपरे ततः पूर्वं किं कथयति व्याख्याता लटि प्रथमपुरुषबहुवचनं नास्ति इत्यर्थः बहुवचनं नास्ति एव लटि प्रथमपुरुषस्य बहुवचनं नास्ति एव अग्रे कथयति बहुवचनपरः इत्यन्ये न प्रयुज्यते इति शेषः नाम न प्रयुज्यते इत्यस्य गतपङ्क्तेः अग्रिमपङ्क्तौ अर्थः योजनीयः
न प्रयुज्यते इत्यर्थः। नाम बहुवचने क्वापि अस्य रूपाणि एव न भवन्ति इति केचन कथयन्ति। कथयति अस्मिन् पक्षे पुरुषत्रये बहुवचनं नास्ति। ओह्, नाम बहुवचने पुरुषत्रये अपि क्वापि तत्र बहुवचनमेव नास्ति इति। झिपरे इत्यन्ये, नाम झिपरे न प्रयुज्यते तदेव कथयति। न प्रयुज्यते इति शेषः, नाम झिप् प्रत्यये परतः अस्य प्रयोगः एव नास्ति इति अन्ये केचन आचार्याः कथयन्ति। कथयति अस्मिन् पक्षे लिडादिष्वपि बहुवचनं नास्ति इति भावः इति। यतो झि प्रत्ययस्तु सर्वत्र भवति, अन्तादेशः तु सर्वत्र नापि स्यात्। अस्तु, कथयति अत्र लिटि अस्तु अग्रे लिटः विचारमादाय विचारः वर्तते। ततः पूर्वमस्य रूपाणि वयं लटि कथयामः तर्हि वक्ति वक्तः इत्येव वचन्ति इति न भवति। अन्येषां मते तु तत्र बहुवचनरूपाणि सर्वथा न भवन्ति इत्यपि अस्माभिः पठितं, परन्तु तद् मतान्तरं वर्तते। अतः अन्यत्र वयम् अन्यानि रूपाणि बहुवचने अपि अत्र वदामः। वक्षिवक्थः, वक्था वच्मि वच्वः वच्मः इति एवं रूपाणि भवन्ति। सम्यक्। तत्र मूले वग्धि इति रूपम् अस्ति खलु, तत् प्रायः लोटः रूपम् अस्ति। अस्तु पश्यामः, व्याख्याता किं कथयन्नस्ति इदानीं तद् क्रमेण गच्छामः। कथयति न प्रयुज्यते इति शेषः। अस्तु, अस्मिन् पक्षे लिडादिष्वपि बहुवचनं नास्ति। अस्तु, अग्रिमपङ्क्तिः तत्र लिटि अकिति लिट्यभ्यासस्योभयेषाम् इति सम्प्रसारणम् उवाच इति कथयति। कथयति किति तु वचिस्वबीजजादिनां किति सम्प्रसारणम् ऊचतुः, उवाच ऊचतुः ऊचुः। सम्यक्, मध्यमपुरुषस्य एकवचने उवचिथ उवक्थ विकल्पेन इट्, उवचिथ उवक्थ, द्विवचने ऊचथुः, बहुवचने ऊचा, मध्यमपुरुषस्य उत्तमपुरुषस्य एकवचने उवाच उवच अथवा उवच उवाच, अर्थात् तदेव अणनुत्तमो वा। ऊचिव ऊचिम, व्याख्यात्र ऊचिव इति एकं रूपं प्रदत्तं। लुटः रूपं कथयति वक्ता, वक्ता वक्तारौ वक्तारः, वक्तासि वक्तास्थः वक्तास्थ, वक्तास्मि वक्तास्वः वक्तास्मः। लृटः रूपं व्याख्याता कथयति वक्ष्यति, वक्ष्यति वक्षतः वक्ष्यन्ति, वक्ष्यसि वक्षथः वक्ष्यथ, वक्ष्यामि वक्ष्यावः वक्ष्यामः। ततः लोटः कथयति वक्तु, अन्यानि रूपाणि कथं वक्तु वक्तात् वक्तां वचन्तु, एवं खलु। वग्धि मूले रूपं दत्तमस्ति खलु, वग्धि वक्तात् वक्तं वक्ता, वचानि वचाव वचाम, एवं खलु आडुत्तमस्य विद्या। ततः कथयति वच्यादिति विधिलिङ्गिरूपं मूले उक्तं खलु, वच्यात् कथं रूपाणि वच्यात् वच्यास्तां वच्युः, वच्याः वच्यास्तं वच्यास्त, वच्यासं वच्यास्व नैव वच्याः वच्यातं वच्यात, वच्यां वच्याव वच्याम इति विधिलिङ्गकारे रूपाणि। कथयति व्याख्याता आशीर्लिङ्गि वचिस्वपि यजाजनाङ्किति इति सम्प्रसारणमत्वा आह उच्यादिति। उच्यात् उच्यास्ताम् उच्यासुः, उच्याः उच्यास्तं उच्यास्ता, उच्यासम् उच्यास्व उच्यास्म, एवं रूपाणि। ततः अवोचत्, कः लकारः लुङ् लकारः एषः वर्तते। कथयति लुङि
अस्यति वक्तिख्यातिभ्योम् इति चलेः अङि वच उम् इति सूत्रं पूर्वं पठितमेव अस्ति इति भावः। नाम उम् इति आदेशो भवति। अतः अवोचत्, अवोचताम्, अवोचन्, अवोचः, अवोचतम्, अवोचत, अवोचम्, अवोचाव, अवोचाम। सम्यक्। ततः लृङ् लकारः भवति अग्रे। तस्य रूपाणि कथम्? अवक्षत्, अवक्षताम्, अवक्ष्यन्, अवक्ष्यः, अवक्षतम्, अवक्षत, अवक्ष्यम्, अवक्ष्याव, अवक्ष्याम। समीचीनम्। ततः अग्रे धातुः अग्रिमः अस्माभिः पठनीयः। व्याख्याता इङ्गितं करोति विदज्ञान इति। चतुष्षष्ट्युत्तरसहस्रतमः धातुः। विदज्ञाने ज्ञानार्थकः अयं धातुः अदादिगणस्थः। सम्यक्। अत्र बहुविधः विशेषः तत्र पठनीयः वर्तते। पश्यामः। व्याख्याता कथयति अनिट्सु लुग्विकरणस्य अग्रहणात् अयं सेट्। लुग्विकरणः नाम अदादिगणस्थः, तस्य ग्रहणं तत्र अनिट् कारिकासु न कृतं वर्तते अथवा अनिट्सु धातुषु न कृतं वर्तते। अतः अयं धातुः सेडेव वर्तते। स च विवेकः ऊदृदन्तैः इत्यादीनां कारिकाणां स्वाध्यायेन अस्माभिः ज्ञातो भवति। तच्च अस्माभिः विस्तरेण पूर्वं पठितम्। अस्तु। विशेषः अत्र उच्यते। तत्र लटि एव कश्चन विशेषः वर्तते। सूत्रं तदर्थम् उच्यते। तार्तीकं सूत्रम् एव अत्र अस्ति अग्रे, अर्थात् तृतीयाध्यायस्थं विदो लटो वा। तृतीयाध्यायस्य चतुर्थपादः 83तमं सूत्रमिदम्। तत्र विदः इति पञ्चम्यन्तं भवति, लटः इति षष्ठ्यन्तं भवति, वा इति तु अव्ययपदं भवति। आहत्य त्रीणि इमानि पदानि अस्मिन् सूत्रे भवन्ति। व्याख्याता कथयति परस्मैपदानां णलतु सुस्थलतु सणल्वमाः इत्यादि सूत्रमनुवर्तते। सम्यक्। ततः विद इति पञ्चमी, तस्य सूत्रस्य समग्रस्यापि अनुवर्तनमस्ति इति कथयति। तदेव तद् अर्थं विज्ञाय इतोपि स्फुटता भविष्यति यत् कुतः समग्रस्यापि अत्र सूत्रस्य अनुवर्तनमपेक्षितमिति। कथयति वेद इति पञ्चमी तदाह वेत्तेर्लट इति सूत्रार्थः द्रष्टव्यः। वेत्तेः नाम विदज्ञाने इति यः धातुः वर्तते तस्य वेत्तेः लटः परस्मैपदानां णलादयो वा स्युः इति। नाम विदधातोः यः लट् वर्तते तस्य स्थाने तदेव पदसंज्ञकाः ये वर्तन्ते विहिताः तेषां स्थाने णलादयः विकल्पेन भवन्ति इति। कथयति विन्दति विद्यत्योस्तु शेन शना च व्यवधानात् नैते आदेशाः। एवं खलु। विन्दति अर्थात् रौधादिकः, रुदादिभ्यश्नम्, एवं वा इति चिन्तयामि। पश्यामः, अग्रे आयास्यति धातुः। विद्यत्योस्तु एषः दैवादिकः, दिवादिभ्यः शन्। विद्यस्तु शेन शप
नैव तौदादिकः विन्दतिः तौदादिकः शेन यतोहि श इति विकरणप्रत्ययः क्व भवति तुदादिभ्यः शः सम्यक् सम्यक् तर्हि विन्दति इति तौदादिकः विद्यदिति दैवादिकः यतोहि विकरणेन तद् गृहीतुं शक्नुमः शना च व्यवधानात् नैते आदेशाः एवं खलु इति परस्मैपदसंज्ञकः कश्चन परतः अपेक्षितः अतः मध्ये आभ्यां विकरणाभ्यां व्यवधानं क्रियते इति कृत्वा एते आदेशाः न भवन्ति इत्यर्थः एवं खलु ततः इत्यादि इति मूले उक्तं खलु पश्यन्तु वेदविदतुः विदुः वेत्थ विदथुः विदा वेदविद्व विद्म इति तत्र णलादीनाम् आदेशपक्षे अयं विशेषः भवति वा न वा लटः एषः विषयः अस्ति इति स्मर्तव्यं लटि इमानि रूपाणि वर्तन्ते वेद अर्थात् जानाति विदतुः अर्थात् जानीतः विदुः अर्थात् जानन्ति इति भावः तर्हि प्रथमपुरुषः वेदविदुतुः विदुः वेत्थविदुतुः विदा मध्यमपुरुषे उत्तमपुरुषे वेदविद्व विद्म इति सम्यक् तदनन्तरं पक्षे वेत्ति वित्त इत्यादि व्याख्याता किं कथयति यत्र इत्यादि इति सर्वाणि रूपाणि कथयन् अस्ति तावदेव वेत्ति वित्तः विदन्ति व्याख्याता कथयति मध्यमपुरुषस्य रूपाणि कथयति वेत्सि वित्थः वित्थ उत्तमपुरुषस्य कथयति वेद्मि विद्वः विद्मः इति समीचीनम् अग्रे कथयति विविदतुरिति वा न वा इमानि लिटि रूपाणि भवन्ति विवेद विविदतुः उषविदजागृभ्योऽन्यतरस्याम् इत्यां पक्षे इति सूत्रं पूर्वं पठितमस्ति अस्माभिः उषदाहे प्रायः इति धातुपठनवेलायाम् इत्यां पक्षे विदः इत्यकारान्तनिपातनात् न लघुपदगुणः विदाञ्चकार वेदित अस्तु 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 इमानि तदेव उषविदजागृभ्योऽन्यतरस्यामिति सूत्रस्थकार्यविकल्पं पुरस्कृत्य अयमादेशः भवति किमुच्यते अदन्तः यः विदधातुः एतादृशं तत्र निपात्यते क्व उषविदजागृभ्योऽन्यतरस्याम् अतः तदेव आम् इत्यस्य अनुप्रयोगः भवति विकल्पेन भवति सम्यक् लिटि एवं खलु आम् यदा परतः भवति तदा अयं धातुः अदन्तः एव भवति तत्र निपातितं वर्तते नाम अस्य अकारान्तत्वं निपातितं वर्तते इत्युच्यते परन्तु एषा व्यवस्था तु तत्र आमः पक्षे वर्तते एवं खलु आमः अभावे तु रूपाणि उच्यमानानि एव सन्ति खलु विवेद विविदतुः एवं खलु विविदुः एवं खलु मध्यमपुरुषे विवेदिथ विविदथुः विविद उत्तमपुरुषे विवेद विविदिव विविदिम सम्यक् इदानीम् आमः यदा अनुप्रयोगः भविष्यति तदा तु त्रिविधानि रूपाणि इतोपि लप्स्यन्ते व्याख्याता किं कथयन् अस्ति पश्यन्तु
व्याख्यातक्रमेण गच्छन् अस्ति। नाम आमः अनुप्रयोगाभावपक्षे रूपद्वयं मूले खलु प्रदत्तं किं विवेदविविदतुः। तदनन्तरं व्याख्याता बहुवचनस्य रूपं कथयन् अस्ति विविदुः एवं खलु मध्यमपुरुषस्य कथयति विवेदितविविदथुः विविद उत्तमपुरुषस्यापि कथयति विवेदविविदिव विविदिम एवं खलु आं पक्षे इति कथयति न लघुपदगुणः इत्यन्वयः। नाम तत्र अकारान्तत्वं भवति अतः लघुपदगुणः न भवति। अकारान्तत्वं च उषविदजाग्रिभ्यो नगरस्यामिति सूत्रे निपातनात् अत्र स्वीक्रियते। कुतः अकारान्तनिपातनादिति तदेव कथयन् अस्ति उषविदजाग्रिभ्यो नगरस्यामिति सूत्रे विद इति अकारान्तत्वम् आं सन्नियोगेन निपात्यते इत्यर्थः। आमि अतो लोपः आमि प्रतः अतः लोपः भवति। तस्य स्थानिपदभावात् न लघुपदगुणः इति भावः अकारान्तनिपातनत्वस्य अयं तत्र लाभः सम्यक्। अतः मूले एकं रूपं दत्तं विदाञ्चकार इति कृधातोः अनुप्रयोगे। धातुः अयं सकर्मकः खलु अतः विदाञ्चकार विदाञ्चक्रुतुः विदाञ्चक्रुः विदाञ्चकर्थ विदाञ्चक्रुतुः विदाञ्चक्र विदाञ्चकार विदाञ्चकर विदाञ्चक्रुव विदाञ्चक्रिम सम्यक् इति कृधातोः अनुप्रयोगे सति भूधातोः अनुप्रयोगे विदां बभूव विदां बभूवतुः विदां बभूवुः विदां बभूविथ विदां बभूवथुः विदां बभूव विदां बभूव विदां बभूविव विदां बभूविम सम्यक्। तदनन्तरम् अग्रे असधातोः अनुप्रयोगे अपि रूपाणि भवन्ति खलु अतः विदामास विदामासतुः विदामासुः विदामासिथ विदामासत्थुः विदामास विदामास विदामासिव विदामासिम इमानि रूपाणि। ततः इति लिटः विषयः अत्र सम्पन्नः। अधुना तत्र अग्रे लकारः लुट् लकारः भवति। तत्र वेदिता इति रूपमेकं मूले प्रदत्तं। व्याख्याता तत्र कथयति अस्तु व्याख्याता तु अग्रे लृटः विषये कथयन् अस्ति अतः वयं लुटः रूपाणि वदामः। अत्र वेदिता वेदितारो वेदितारः वेदितासि वेदितास्थः वेदितास्थ वेदितास्मि वेदितास्वः वेदितास्मः सम्यक्। ततः व्याख्याता कथयति वेदिष्यतीत्यपि ज्ञेयं नाम लृट् लकारे वेदिष्यति वेदिष्यतः वेदिष्यन्ति वेदिष्यसि वेदिष्यथः वेदिष्यथ वेदिष्यामि वेदिष्यावः वेदिष्यामः सम्यक्। इदानीम् अग्रे अत्र कश्चन विशेषः लोटि उच्यमानः वर्तते। तदर्थम् अस्माभिः सूत्रम् अग्रे पठ्यते। तदर्थं सूत्रमुच्यते विदां कुर्वन्त्वित्यन्यतरस्याम् इति इत्यस्ति सूत्रम्। सूत्रस्य पदच्छेदः द्रष्टव्यः। विदां कुर्वन्तु इति लोटः क्रियापदस्य अनुकरणं कृतं वर्तते। इति इति अव्ययपदं भवति। अन्यतरस्याम् इत्यपि सप्तमे विभक्तिप्रतिरूपकम् अव्ययं विकल्पार्थद्योतकं सम्यक् कथयति व्याख्याता क्रिञ्चानुप्रयुज्यते रिटि इत्युत्तरमिदं सूत्रं सम्यक्। इति शब्दः प्रकारे नाम प्रकारार्थे इति शब्दः अत्र प्रयुक्तः वर्तते। अग्रे कथयति एवं जातीयकं वैकल्प्येन प्रत्येतव्यमित्यर्थः इति एवं खलु। तद् इतोपि यदा विस्तरेण सूत्रार्थः स्पष्टः भविष्यति इतोपि
अत्रत्यः विषयः ज्ञातः भविष्यति। कथयति वेत्तेरिति। मूले पश्यन्तु। वेत्तेः लोटि आम् गुणाभावः लोटः लुक् लोडन्तकरोत्यनुप्रयोगश्च वा निपात्यते इत्यर्थः। अवगतः किल अर्थः? यदा लोट् लकारः परतः भवति तर्हि विदधातोः आम् प्रत्ययः तादृश आम् प्रत्यये परतः लघुपदगुणस्य अभावः लोटः लुक् अपि च लोडन्तकृधातोः अनुप्रयोगः इति इमानि सर्वाणि अपि कार्याणि विकल्पेन भवन्ति। सम्यक्। वेत्तेः लोटि आम् आमः अनुप्रयोगः भवति। गुणाभावः गुणः न भवति, अन्यथा वेदाङ् इति भवेत्। गुणाभावः तद् निपातनवशादेव। लोटः लुक्, यः लोट् भवति तस्य लुक् भवति। एतावता अस्माभिः लिटि एव आमः व्यवस्था दृष्टा खलु। एषः लोट् अस्ति, लोटि अपि आमः व्यवस्था अस्माभिः विशेषेण अत्र दृश्यमाना वर्तते, अवलोक्यमाना वर्तते। त्रिविधं रूपम् अत्र भविष्यति, कदाचित् ततोपि अधिकं स्यात्, नाम तातनादिकं सम्मेल्य द्रक्ष्यामः। अस्तु। लोटः लुक् लोडन्तकरोत्यनुप्रयोगश्च वा, नाम कृधातोः अनुप्रयोगः च विकल्पेन अत्र भवति इति भावः। व्याख्याता क्रमशः बोधयन्नस्ति। कथयति वेत्तेरिति कथयति लुग्विकरणात् विदधातोः लोटि परे आम् प्रत्ययः निपात्यते इत्यर्थः। समीचीनं। लोडन्तेति मूले उक्तं खलु, किं लोडन्तकरोत्यनुप्रयोगश्च आमन्तात् विदेः लोडन्तक्रियधातोः नाम विदधातुः तादृशः यः आमन्तः वर्तते ततः लोडन्तक्रियधातोः अनुप्रयोगश्च निपात्यते इत्यर्थः। सम्यक्। इति सूत्रार्थः ज्ञातः। विदां करोतु इत्यादीनि रूपाणि साधनीयानि सन्ति, तानि निर्मास्यन्ते, तानि वक्ष्यन्ते। समीचीनं। परन्तु ततः पूर्वम् अन्योपि सैद्धान्तिकः विषयः कश्चन उच्यमानः वर्तते, सोऽपि पठनीयः। कथयति ननु विदां कुर्वन्तु इति लोटि, व्याख्याता कथयति विदां कुर्वन्तु इति लोटि प्रथमपुरुष बहुवचनस्यैव सूत्रे निर्देशात् कथं लोडन्तसामान्य अनुप्रयोगः इत्यतः, नाम एकवचने द्विवचने वा तत्र लोडन्तसामान्यस्य अनुप्रयोगः सर्वत्रापि स्यात् इति वक्तुं न शक्यते खलु। यतोहि तत्र तु कुर्वन्तु इति बहुवचनान्तं दृश्यते खलु। इत्यतः पुरुषेति मूले पश्यन्तु, पुरुषवचनेन विवक्षिते इति शब्दात्। कथयति कुर्वन्तु इति प्रथमपुरुषो बहुवचनं च न विवक्षितमित्यर्थः। तयोस्तु न अन्तरीयकम् उच्चारणमिति भावः। एवं खलु। पुरुषं वा तत्र प्रथमपुरुषः बहुवचनमेव अत्र अस्ति इति नास्ति। कुतः? कथयति इति शब्दात् इति तस्य प्रकारवचनस्य लोकप्रयोगानुसारित्वात् इति भावः। इति शब्दः प्रकारवचनः वर्तते। अतः इति शब्दस्य प्रकारवचनत्वसामर्थ्यात् प्रकृते सर्वत्रापि, नाम सर्वस्मिन्नपि लकारे अस्य लोडन्तक्रियधातोः अनुप्रयोगः भविष्यति आमन्तात् विदेः। एवं खलु इति कश्चन विशेषः अत्र उक्तः। यद्यपि विदां करोतु इति रूपम् अग्रे साधनीयं वर्तते, परन्तु ततः पूर्वं
इतोपि किञ्चन सूत्रम् अत्र अस्माभिः पठनीयं वर्तते। तनादिग्निभ्य उः इति तत् वयम् अग्रिमे पाठे पठिष्यामः। वेदाङ्कुर्वन्तु इति सूत्रस्थविचारः अपि विस्तरेण अग्रिमे नाम प्रयोगं पुरस्कृत्य अग्रिमपाठे अस्माभिः पठिष्यते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्या पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्तेषु अदादिप्रकरणस्यास्य अस्माकं क्रमे दशमः एषः पाठः सम्पन्नतामगात्। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।